पद्यं प्रवदन्ति सन्तो वाचा श्रुतीनामपि ये गृह्णन्ति। गजाननं देवगणानताङ्घ्रिं भजेऽहं धैर्यकृतावतंसम्। पादारविन्दार्चनतत्पराणां संसारदावानलभङ्गदक्षं निरन्तरं निर्गतदानतो येस्तं नौमि विघ्नेश्वरं भुजाम्भम्। कृताङ्गरागं नवकुङ्कुमेन मत्तालिमालां मदपङ्कलग्नां निवारयन्तं निजकर्णतालय को विस्मरेत् पुत्रमनुषङ्गशत्रौ। शम्भो जटार्जूटनिवासि गङ्गा जलं समानीय कराम्बुजेन लीलाभिराराक्षि वचमर्चयन्तं गजाननं भक्तियुता भजन्ति। कुमारभुक्तौ पुनरात्महेतो पयोधरौ पर्वतराजपुत्र्या प्रक्षालयन्तं दर्शीकरेण मौग्धेन तं नागमुखं भजामि। त्वया समुद्धृत्य गजास्य हस्तं शिखरा पुष्कर रन्ध्रमुक्ता व्योमाङ्गने ते विचरन्ति तारा कालात्मना मौक्तिकतुल्यभास। क्रीडारते वारिनिधौ गजास्य वेलामतिक्रामति वारिपुरे कल्पावसानं परिचिन्त्य देवा कैलासनाथं श्रुतिभिः स्तुवन्ति। नागानने नागकृतोत्तरीये क्रीडारते देवकुमारसङ्घै त्वयि क्षणं कालगतिं विहाय तौ प्रापतु कन्दुकतामिनेन्दु। मद्दौल्लसत्पञ्चमुखैरजस्त्र मध्यापयन्तं सकलागमार्थान् देवान् ऋषीन् भक्तजनैकमित्रं हेरम्बकारुणमाश्रयामि। पादाम्बुजाभ्यामतिकोमलाभ्यां कृतार्थयन्तं कृपया धरित्रीम् अकारणं कारणमाप्तवाचां तन्नागवक्त्रं न जहाति चेत्। येनार्पितं सत्यवती सुताय पुराणमालिख्य विषाणकोट्या तं चन्द्रमौलिस्तनयं तपोभिराराध्यमानन्दघनं भजामि। पदं श्रुतीनां पदं स्तुतीनां लीलावतारं परमात्ममूर्ते नागात्मको वा पुरुषात्मको वेद्यभेद्यमाद्यं भज विघ्नराजम्। पाशाङ्कुशो भग्नरदं त्वभीष्टं करैर्दधानं कररन्ध्रमुक्तै मुक्ताफलाभै पृथुश्रीकरौघै सिञ्चन्तमङ्गं शिवयोर्भजामि। अनेकमेकं गजमेकदन्तं चैतन्यरूपं जगदादिबीजं ब्रह्मेति यं ब्रह्मविदो वदन्ति तं शम्भुसूनुं सततं भजामि। अङ्के स्थियाता निजवल्लभाया मुखाम्बुजालोकनलोलनेत्रं स्मेरान्नाब्जं मदवैभवेन रुद्धं भजे विश्वविमोहनं तम्। ये पूर्वमाराध्य गजाननं त्वां सर्वाणि शास्त्राणि पठन्ति तेषां त्वत्तो न चान्यत् प्रतिपाद्यमस्ति तदस्ति चेत् सत्यं सत्यकल्पम्। हिरण्यवर्णं जगदीशितारं कविं पुराणं रविमण्डलस्थं गजाननं यं प्रवदन्ति सन्तस्तकालयोगैस्तमहं प्रपद्ये। वेदान्तगीतं पुरुषं भजेह मात्मानमानन्दघनं हृदिस्थं गजाननं यन्महसा जनानां विघ्नान्धकारो विलयं प्रयाति। शम्भो समालोक्य जटाकलापे शशाङ्कखण्डं निजपुष्करेण स्वभग्नदन्तं प्रविचिन्त्य मौढ्यान्ता कर्ष्टु काम श्रियमातनोतु। विघ्नार्गलानां विनिपातनार्थं यं नारिकेलै कदलीफलाद्यै प्रभावयन्तो मदवारणास्यं प्रभुं सदाभीष्टमहं भजेतम्। यज्ञैरनेकैर्बहुभिस्तपोभिराराध्यमाद्यं गजराजवक्त्रं स्तुत्यानयायै विधिना स्तुवन्ति ते सर्वलक्ष्मी इधयो भवन्ति। इति श्रीगणेशस्तोत्रं सम्पूर्णम्। ओंकारमाद्यं प्रवदन्ति सन्तो वाचा श्रुतीनामपि ये गृह्णन्ति गजाननं देवगणानताङ्घ्रिं भजेऽहं धैर्यकृतावतंसम्। पादारविन्दार्चनतत्पराणां संसारदावानलभङ्गदक्षं निरन्तरं निर्गतदानतोयेस्तं नौमि विघ्नेश्वरं भुजाम्भम्। कृताङ्गरागं नवकुङ्कुमेन मत्तालिमालां मदपङ्कलग्नां निवारयन्तं निजकर्णतालय को विस्मरेत् पुत्रमनुषङ्गशत्रौ। शम्भो जटार्जूटनिवासि गङ्गा जलं समानीय कराम्बुजेन लीलाभिराराचि वचमर्चयन्तं गजाननं भक्तियुता भजन्ति। कुमारभुक्तौ पुनरात्महेतो पयोधरौ पर्वतराजपुत्र्या प्रक्षालयन्तं दर्शीकरेण मौग्धेन तं नागमुखं भजामि। त्वया समुद्धृत्य गजास्य हस्तं शिखरा पुष्कर रन्ध्रमुक्ता व्योमाङ्गने ते विचरन्ति तारा कालात्मना मौक्तिकतुल्यभास। क्रीडारते वारिनिधौ गजास्य वेलामति क्रामति वारिपुरे कल्पावसानं परिचिन्त्य देवा कैलासनाथं श्रुतिभिः स्तुवन्ति। नागानने नागकृतोत्तरीये क्रीडारते देवकुमारसङ्घै त्वयि क्षणं कालगतिं विहाय तौ प्रापतु कन्दुकतामिनेन्दु। मद्दौल्लसत्पञ्चमुखैरजस्त्र मध्यापयन्तं सकलागमार्थान् देवान् ऋषीन् भक्तजनैकमित्रं हेरम्बकारुणमाश्रयामि। पादाम्बुजाभ्यामतिकोमलाभ्यां कृतार्थयन्तं कृपया धरित्रीम् अकारणं कारणमाप्तवाचां तन्नागवक्त्रं न जहाति चेत्। येनार्पितं सत्यवती सुताय पुराणमालिख्य विषाणकोट्या तं चन्द्रमौलिस्तनयं तपोभिराराध्यमानन्दघनं भजामि। पदं श्रुतीनां पदं स्तुतीनां लीलावतारं परमात्ममूर्ते नागात्मको वा पुरुषात्मको वेद्यभेद्यमाद्यं भज विघ्नराजम्। पाशाङ्कुशो भग्नरदं त्वभीष्टं करैर्दधानं कररन्ध्रमुक्तै मुक्ताफलाभय। पृथुश्रीकरौघै सिञ्चन्तमङ्गं शिवयोर्भजामि। अनेकमेकं गजमेकदन्तं चैतन्यरूपं जगदादिबीजं ब्रह्मेति यं ब्रह्मविदो वदन्ति तं शम्भुसूनुं सततं भजामि। अङ्के स्थियाता निजवल्लभाया मुखाम्बुजालोकनलोलनेत्रं स्मेरान्नाब्जं मदवैभवेन रुद्धं भजे विश्वविमोहनं तम्। ये पूर्वमाराध्य गजाननं त्वां सर्वाणि शास्त्राणि पठन्ति तेषां त्वत्तो न चान्यत् प्रतिपाद्यमस्ति तदस्ति चेत् सत्यं सत्यकल्पम्। हिरण्यवर्णं जगदीशितारं कविं पुराणं रविमण्डलस्थं गजाननं यं प्रवदन्ति सन्तस्तकालयोगैस्तमहं प्रपद्ये। वेदान्तगीतं पुरुषं भजेऽहमात्मानमानन्दघनं हृदिस्थं गजाननं यन्महसा जनानां विघ्नान्धकारो विलयं प्रयाति। शम्भो समालोक्य जटाकलापे शशाङ्कखण्डं निजपुष्करेण स्वभग्नदन्तं प्रविचिन्त्य मौढ्यान्धाकर्ष्टु काम श्रियमातनोतु। विघ्नार्गलानां विनिपातनार्थं यं नारिकेलै कदलीफलाद्यै प्रभावयन्तो मदवारणास्यं प्रभुं सदाभीष्टमहं भजेतम्। यज्ञैरनेकैर्बहुभिस्तपोभिराराध्यमाद्यं गजराजवक्त्रं स्तुत्यानयाये विधिना स्तुवन्ति ते सर्वलक्ष्मी इधयो भवन्ति। इति श्रीगणेशस्तोत्रं सम्पूर्णम्। ओंकारमाद्यं प्रवदन्ति सन्तो वाचा श्रुतीनामपि ये गृह्णन्ति गजाननं देवगणानताङ्घ्रिं भजेऽहं धैर्यकृतावतंसम्। पादारविन्दार्चनतत्पराणां संसारदावानलभङ्गदक्षं निरन्तरं निर्गतदानतो येस्तं नौमि विघ्नेश्वरं भुजाम्भम्। कृताङ्गरागं नवकुङ्कुमेन मत्तालिमालां मदपङ्कलग्नां निवारयन्तं निजकर्णतालय को विस्मरेत् पुत्रमनुषङ्गशत्रौ। शम्भो जटार्जूटनिवासि गङ्गा जलं समानीय कराम्बुजेन लीलाभिराराचि वचमर्चयन्तं गजाननं भक्तियुता भजन्ति। कुमारभुक्तौ पुनरात्महेतो पयोधरौ पर्वतराजपुत्र्या प्रक्षालयन्तं करश्रीकरेण मौग्धेन तं नागमुखं भजामि। त्वया समुद्धृत्य गजास्य हस्तं शिखरा पुष्कर रन्ध्रमुक्ता व्योमाङ्गने ते विचरन्ति तारा कालात्मना मौक्तिकतुल्यभास। क्रीडारते वारिनिधौ गजास्य वेलामति क्रामति वारिपुरे कल्पावसानं परिचिन्त्य देवा कैलासनाथं श्रुतिभिः स्तुवन्ति। नागानने नागकृतोत्तरीये क्रीडारते देवकुमारसङ्घै त्वयि क्षणं कालगतिं विहाय तौ प्रापतु कन्दुकतामिनेन्दु। मद्दौल्लसत्पञ्चमुखैरजस्त्र मध्यापयन्तं सकलागमार्थान् देवान् ऋषीन् भक्तजनैकमित्रं हेरम्बकारुणमाश्रयामि। पादाम्बुजाभ्यामतिकोमलाभ्यां कृतार्थयन्तं कृपया धरित्रीम् अकारणं कारणमाप्तवाचां तन्नागवक्त्रं न जहाति चेत्। येनार्पितं सत्यवती सुताय पुराणमालिख्य विषाणकोट्या तं चन्द्रमौलिस्तनयं तपोभिराराध्यमानन्दघनं भजामि। पदं श्रुतीनां पदं स्तुतीनां लीलावतारं परमात्ममूर्ते नागात्मको वा पुरुषात्मको वेद्यभेद्यमाद्यं भज विघ्नराजम्। पाशाङ्कुशो भग्नरदं त्वभीष्टं करैर्दधानं कररन्ध्रमुक्तै मुक्ताफलाभै पृथुशीकरौघै सिञ्चन्तमङ्गं शिवयोर्भजामि। अनेकमेकं गजमेकदन्तं चैतन्यरूपं जगदादिबीजं ब्रह्मेति यं ब्रह्मविदो वदन्ति तं शम्भुसूनुं सततं भजामि। अङ्के स्थियाता निजवल्लभाया मुखाम्बुजालोकनलोलनेत्रं स्मेरान्नाब्जं मदवैभवेन रुद्धं भजे विश्वविमोहनं तम्। ये पूर्वमाराध्य गजाननं त्वां सर्वाणि शास्त्राणि पठन्ति तेषां त्वत्तो न चान्यत् प्रतिपाद्यमस्ति तदस्ति चेत् सत्यं सत्यकल्पम्। हिरण्यवर्णं जगदीशितारं कविं पुराणं रविमण्डलस्थं गजाननं यं प्रवदन्ति सन्तस्तकालयोगैस्तमहं प्रपद्ये। वेदान्तगीतं पुरुषं भजेऽहमात्मानमानन्दघनं हृदिस्थं गजाननं यन्महसा जनानां विघ्नान्धकारो विलयं प्रयाति। शम्भो समालोक्य जटाकलापे शशाङ्कखण्डं निजपुष्करेण स्वभग्नदन्तं प्रविचिन्त्य मौढ्यान्धाकर्ष्टु काम श्रियमातनोतु। विघ्नार्गलानां विनिपातनार्थं यं नारिकेलै कदलीफलाद्यै प्रभावयन्तो मदवारणास्यं प्रभुं सदाभीष्टमहं भजेतम्। यज्ञैरनेकैर्बहुभिस्तपोभिराराध्यमाद्यं गजराजवक्त्रं स्तुत्यानयाये विधिना स्तुवन्ति ते सर्वलक्ष्मी निधयो भवन्ति। इति श्रीगणेशस्तोत्रं सम्पूर्णम्। ओंकारमाद्यं प्रवदन्ति सन्तो वाचा श्रुतीनामपि ये गृह्णन्ति गजाननं देवगणानताङ्घ्रिं भजेऽहं धैर्यकृतावतंसम्। पादारविन्दार्चनतत्पराणां संसारदावानलभङ्गदक्षं निरन्तरं निर्गतदानतो येस्तं नौमि विघ्नेश्वरं भुजाम्भम्। कृताङ्गरागं नवकुङ्कुमेन मत्तालिमालां मदपङ्कलग्नां निवारयन्तं निजकर्णतालय को विस्मरेत् पुत्रमनुषङ्गशत्रौ। शम्भो जटार्जूटनिवासि गङ्गा जलं समानीय कराम्बुजेन लीलाभिराराचि वचमर्चयन्तं गजाननं भक्तियुता भजन्ति। कुमारभुक्तौ पुनरात्महेतो पयोधरौ पर्वतराजपुत्र्या प्रक्षालयन्तं कर्षीकरेण मुग्धेन तं नागमुखं भजामि। त्वया समुद्धृत्य गजास्य हस्तं शिखरा पुष्कर रन्ध्रमुक्ता व्योमाङ्गने ते विचरन्ति तारा कालात्मना मौक्तिकतुल्यभास। क्रीडारते वारिनिधौ गजास्य वेलामति क्रामति वारिपुरे कल्पावसानं परिचिन्त्य देवा कैलासनाथं श्रुतिभिः स्तुवन्ति। नागानने नागकृतोत्तरीये क्रीडारते देवकुमारसङ्घै त्वयि क्षणं कालगतिं विहाय तौ प्रापतु कन्दुकतामिनेन्दु। मद्दौल्लसत्पञ्चमुखैरजस्त्र मध्यापयन्तं सकलागमार्थान् देवान् ऋषीन् भक्तजनैकमित्रं हेरम्बकारुणमाश्रयामि। पादाम्बुजाभ्यामतिकोमलाभ्यां कृतार्थयन्तं कृपया धरित्रीम् अकारणं कारणमाप्तवाचां तन्नागवक्त्रं न जहाति चेत्। येनार्पितं सत्यवती सुताय पुराणमालिख्य विषाणकोट्या तं चन्द्रमौलिस्तनयं तपोभिराराध्यमानन्दघनं भजामि। पदं श्रुतीनां पदं स्तुतीनां लीलावतारं परमात्ममूर्ते नागात्मको वा पुरुषात्मको वेद्यभेद्यमाद्यं भज विघ्नराजम्। पाशाङ्कुशो भग्नरदं त्वभीष्टं करैर्दधानं कररन्ध्रमुक्तै मुक्ताफलाभै पृथुशीकरौघै सिञ्चन्तमङ्गं शिवयोर्भजामि। अनेकमेकं गजमेकदन्तं चैतन्यरूपं जगदादिबीजं ब्रह्मेति यं ब्रह्मविदो वदन्ति तं शम्भुसूनुं सततं भजामि। अङ्के स्थियाता निजवल्लभाया मुखाम्बुजालोकनलोलनेत्रं स्मेरान्नाब्जं मदवैभवेन रुद्धं भजे विश्वविमोहनं तम्। ये पूर्वमाराध्य गजाननं त्वां सर्वाणि शास्त्राणि पठन्ति तेषां त्वत्तो न चान्यत् प्रतिपाद्यमस्ति तदस्ति चेत् सत्यं सत्यकल्पम्। हिरण्यवर्णं जगदीशितारं कविं पुराणं रविमण्डलस्थं गजाननं यं प्रवदन्ति सन्तस्तकालयोगैस्तमहं प्रपद्ये। वेदान्तगीतं पुरुषं भजेऽहमात्मानमानन्दघनं हृदिस्थं गजाननं यन्महसा जनानां विघ्नान्धकारो विलयं प्रयाति। शम्भो समालोक्य जटाकलापे शशाङ्कखण्डं निजपुष्करेण स्वभग्नदन्तं प्रविचिन्त्य मौढ्यान्धाकर्ष्टु काम श्रियमातनोतु। विघ्नार्गलानां विनिपातनार्थं यं नारिकेलै कदलीफलाद्यै प्रभावयन्तो मदवारणास्यं प्रभुं सदाभीष्टमहं भजेतम्। यज्ञैरनेकैर्बहुभिस्तपोभिराराध्यमाद्यं गजराजवक्त्रं स्तुत्यानयाये विधिना स्तुवन्ति ते सर्वलक्ष्मी इधयो भवन्ति। इति श्रीगणेशस्तोत्रं सम्पूर्णम्। ओंकारमाद्यं प्रवदन्ति सन्तो वाचा श्रुतीनामपि ये गृह्णन्ति गजाननं देवगणानताङ्घ्रिं भजेऽहं धैर्यकृतावतंसम्। पादारविन्दार्चनतत्पराणां संसारदावानलभङ्गदक्षं निरन्तरं निर्गतदानतो येस्तं नौमि विघ्नेश्वरं भुजाम्भम्। कृताङ्गरागं नवकुङ्कुमेन मत्तालिमालां मदपङ्कलग्नां निवारयन्तं निजकर्णतालय को विस्मरेत् पुत्रमनुषङ्गशत्रौ। शम्भो जटार्जूटनिवासि गङ्गा जलं समानीय कराम्बुजेन लीलाभिराराचि वचमर्चयन्तं गजाननं भक्तियुता भजन्ति। कुमारभुक्तौ पुनरात्महेतो पयोधरौ पर्वतराजपुत्र्या प्रक्षालयन्तं कर्षीकरेण मुग्धेन तं नागमुखं भजामि। त्वया समुद्धृत्य गजास्य हस्तं शिखरा पुष्कर रन्ध्रमुक्ता व्योमाङ्गने ते विचरन्ति तारा कालात्मना मौक्तिकतुल्यभास। क्रीडारते वारिनिधौ गजास्य वेलामति क्रामति वारिपुरे कल्पावसानं परिचिन्त्य देवा कैलासनाथं श्रुतिभिः स्तुवन्ति। नागानने नागकृतोत्तरीये क्रीडारते देवकुमारसङ्घै त्वयि क्षणं कालगतिं विहाय तौ प्रापतु कन्दुकतामिनेन्दु। मद्दौल्लसत्पञ्चमुखैरजस्त्र मध्यापयन्तं सकलागमार्थान् देवान् ऋषीन् भक्तजनैकमित्रं हेरम्बकारुणमाश्रयामि। पादाम्बुजाभ्यामतिकोमलाभ्यां कृतार्थयन्तं कृपया धरित्रीम् अकारणं कारणमाप्तवाचां तन्नागवक्त्रं न जहाति चेत्। येनार्पितं सत्यवती सुताय पुराणमालिख्य विषाणकोट्या तं चन्द्रमौलिस्तनयं तपोभिराराध्यमानन्दघनं भजामि। पदं श्रुतीनां पदं स्तुतीनां लीलावतारं परमात्ममूर्ते नागात्मको वा पुरुषात्मको वेद्यभेद्यमाद्यं भज विघ्नराजम्। पाशाङ्कुशो भग्नरदं त्वभीष्टं करैर्दधानं कररन्ध्रमुक्तै मुक्ताफलाभै पृथुशीकरौघै सिञ्चन्तमङ्गं शिवयोर्भजामि। अनेकमेकं गजमेकदन्तं चैतन्यरूपं जगदादिबीजं ब्रह्मेति यं ब्रह्मविदो वदन्ति तं शम्भुसूनुं सततं भजामि। अङ्के स्थियाता निजवल्लभाया मुखाम्बुजालोकनलोलनेत्रं स्मेरान्नाब्जं मदवैभवेन रुद्धं भजे विश्वविमोहनं तम्। ये पूर्वमाराध्य गजाननं त्वां सर्वाणि शास्त्राणि पठन्ति तेषां त्वत्तो न चान्यत् प्रतिपाद्यमस्ति तदस्ति चेत् सत्यं सत्यकल्पम्। हिरण्यवर्णं जगदीशितारं कविं पुराणं रविमण्डलस्थं गजाननं यं प्रवदन्ति सन्तस्तकालयोगैस्तमहं प्रपद्ये। वेदान्तगीतं पुरुषं भजेऽहमात्मानमानन्दघनं हृदिस्थं गजाननं यन्महसा जनानां विघ्नान्धकारो विलयं प्रयाति। शम्भो समालोक्य जटाकलापे शशाङ्कखण्डं निजपुष्करेण स्वभग्नदन्तं प्रविचिन्त्य मौढ्यान्धाकर्ष्टु काम श्रियमातनोतु। विघ्नार्गलानां विनिपातनार्थं यं नारिकेलै कदलीफलाद्यै प्रभावयन्तो मदवारणास्यं प्रभुं सदाभीष्टमहं भजेतम्। यज्ञैरनेकैर्बहुभिस्तपोभिराराध्यमाद्यं गजराजवक्त्रं स्तुत्यानयायै विधिना स्तुवन्ति ते सर्वलक्ष्मी इधयो भवन्ति। इति श्रीगणेशस्तोत्रं सम्पूर्णम्। ओंकारमाद्यं प्रवदन्ति सन्तो वाचा श्रुतीनामपि ये गृह्णन्ति गजाननं देवगणानताङ्घ्रिं भजेऽहं धैर्यकृतावतंसम्। पादारविन्दार्चनतत्पराणां संसारदावानलभङ्गदक्षं निरन्तरं निर्गतदानतो येस्तं नौमि विघ्नेश्वरं भुजाम्भम्। कृताङ्गरागं नवकुङ्कुमेन मत्तालिमालां मदपङ्कलग्नां निवारयन्तं निजकर्णतालय को विस्मरेत् पुत्रमनुषङ्गशत्रौ। शम्भो जटार्जूटनिवासि गङ्गा जलं समानीय कराम्बुजेन लीलाभिराराक्षि वचमर्चयन्तं गजाननं भक्तियुता भजन्ति। कुमारभुक्तौ पुनरात्महेतो पयोधरौ पर्वतराजपुत्र्या प्रक्षालयन्तं दर्शीकरेण मौग्धेन तं नागमुखं भजामि। तया समुद्धृत्य गजास्य हस्तं शिखरा पुष्कर रन्ध्रमुक्ता व्योमाङ्गने ते विचरन्ति तारा कालात्मना मौक्तिकतुल्यभास। क्रीडारते वारिनिधौ गजास्य वेलामति क्रामति वारिपुरे कल्पावसानं परिचिन्त्य देवा कैलासनाथं श्रुतिभिः स्तुवन्ति। नागानने नागकृतोत्तरीये क्रीडारते देवकुमारसङ्घै त्वयि क्षणं कालगतिं विहाय तौ प्रापतु कन्दुकतामिनेन्दु। मद्दौल्लसत्पञ्चमुखैरजस्त्र मध्यापयन्तं सकलागमार्थान् देवान् ऋषीन् भक्तजनैकमित्रं हेरम्बकारुणमाश्रयामि। पादाम्बुजाभ्यामतिकोमलाभ्यां कृतार्थयन्तं कृपया धरित्रीम् अकारणं कारणमाप्तवाचां तन्नागवक्त्रं न जहाति चेत्। येनार्पितं सत्यवती सुताय पुराणमालिख्य विषाणकोट्या तं चन्द्रमौलिस्तनयं तपोभिराराध्यमानन्दघनं भजामि। पदं श्रुतीनां पदं स्तुतीनां लीलावतारं परमात्ममूर्ते नागात्मको वा पुरुषात्मको वेद्यभेद्यमाद्यं भज विघ्नराजम्। पाशाङ्कुशो भग्नरदं त्वभीष्टं करैर्दधानं कररन्ध्रमुक्तै मुक्ताफलाभै पृथुशीकरौघै सिञ्चन्तमङ्गं शिवयोर्भजामि। अनेकमेकं गजमेकदन्तं चैतन्यरूपं जगदादिबीजं ब्रह्मेति यं ब्रह्मविदो वदन्ति तं शम्भुसूनुं सततं भजामि। अङ्के स्थियाता निजवल्लभाया मुखाम्बुजालोकनलोलनेत्रं स्मेरान्नाब्जं मदवैभवेन रुद्धं भजे विश्वविमोहनं तम्। ये पूर्वमाराध्य गजाननं त्वां सर्वाणि शास्त्राणि पठन्ति तेषां त्वत्तो न चान्यत् प्रतिपाद्यमस्ति तदस्ति चेत् सत्यं सत्यकल्पम्। हिरण्यवर्णं जगदीशितारं कविं पुराणं रविमण्डलस्थं गजाननं यं प्रवदन्ति सन्तस्तकालयोगैस्तमहं प्रपद्ये। वेदान्तगीतं पुरुषं भजेऽहमात्मानमानन्दघनं हृदिस्थं गजाननं यन्महसा जनानां विघ्नान्धकारो विलयं प्रयाति। शम्भो समालोक्य जटाकलापे शशाङ्कखण्डं निजपुष्करेण स्वभग्नदन्तं प्रविचिन्त्य मौग्ध्यान्दाकर्ष्टुकाम श्रियमातनोतु। विघ्नार्गलानां विनिपातनार्थं यं नारिकेलै कदलीफलाद्यै प्रभावयन्तो मदवारणास्यं प्रभुं सदाभीष्टमहं भजेतम्। यज्ञैरनेकैर्बहुभिस्तपोभिराराध्यमाद्यं गजराजवक्त्रं स्तुत्यानयायै विधिना स्तुवन्ति ते सर्वलक्ष्मी इधयो भवन्ति। इति श्रीगणेशस्तोत्रं सम्पूर्णम्। ओंकारमाद्यं प्रवदन्ति सन्तो वाचा श्रुतीनामपि ये गृह्णन्ति गजाननं देवगणानताङ्घ्रिं भजेऽहं धैर्यकृतावतंसम्। पादारविन्दार्चनतत्पराणां संसारदावानलभङ्गदक्षं निरन्तरं निर्गतदानतो येस्तं नौमि विघ्नेश्वरं भुजाम्भम्। कृताङ्गरागं नवकुङ्कुमेन मत्तालिमालां मदपङ्कलग्नां निवारयन्तं निजकर्णतालय को विस्मरेत् पुत्रमनुषङ्गशत्रौ। शम्भो जटार्जूटनिवासि गङ्गा जलं समानीय कराम्बुजेन लीलाभिराराक्षि वचमर्चयन्तं गजाननं भक्तियुता भजन्ति। कुमारभुक्तौ पुनरात्महेतो पयोधरौ पर्वतराजपुत्र्या प्रक्षालयन्तं दर्शीकरेण मौग्धेन तं नागमुखं भजामि। त्वया समुद्धृत्य गजास्य हस्तं शिखरा पुष्कर रन्ध्रमुक्ता व्योमाङ्गने ते विचरन्ति तारा कालात्मना मौक्तिकतुल्यभास। क्रीडारते वारिनिधौ गजस्य वेलामतिक्रामति वारिपुरे कल्पावसानं परिचिन्त्य देवा कैलासनाथं श्रुतिभिः स्तुवन्ति। नागानने नागकृतोत्तरीये क्रीडारते देवकुमारसङ्घै त्वयि क्षणं कालगतिं विहाय तौ प्रापतु कन्दुकतामिनेन्दु। मद्दौल्लसत्पञ्चमुखैरजस्त्र मध्यापयन्तं सकलागमार्थान् देवान् ऋषीन् भक्तजनैकमित्रं हेरम्बकारुणमाश्रयामि। पादाम्बुजाभ्यामतिकोमलाभ्यां कृतार्थयन्तं कृपया धरित्रीम् अकारणं कारणमाप्तवाचां तन्नागवक्त्रं न जहाति चेत्। येनार्पितं सत्यवती सुताय पुराणमालिख्य विषाणकोट्या तं चन्द्रमौलिस्तनयं तपोभिराराध्यमानन्दघनं भजामि। पदं श्रुतीनां पदं स्तुतीनां लीलावतारं परमात्ममूर्ते नागात्मको वा पुरुषात्मको वेद्यभेद्यमाद्यं भज विघ्नराजम्। पाशाङ्कुशो भग्नरदं त्वभीष्टं करैर्दधानं कररन्ध्रमुक्तै मुक्ताफलाभै पृथुश्रीकरौघै सिञ्चन्तमङ्गं शिवयोर्भजामि। अनेकमेकं गजमेकदन्तं चैतन्यरूपं जगदादिबीजं ब्रह्मेति यं ब्रह्मविदो वदन्ति तं शम्भुसूनुं सततं भजामि। अङ्के स्थियाता निजवल्लभाया मुखाम्बुजालोकनलोलनेत्रं स्मेरान्नाब्जं मदवैभवेन रुद्धं भजे विश्वविमोहनं तम्। ये पूर्वमाराध्य गजाननं त्वां सर्वाणि शास्त्राणि पठन्ति तेषां त्वत्तो न चान्यत् प्रतिपाद्यमस्ति तदस्ति चेत् सत्यं सत्यकल्पम्। हिरण्यवर्णं जगदीशितारं कविं पुराणं रविमण्डलस्थं गजाननं यं प्रवदन्ति सन्तस्तकालयोगैस्तमहं प्रपद्ये। वेदान्तगीतं पुरुषं भजेह मात्मानमानन्दघनं हृदिस्थं गजाननं यन्महसा जनानां विघ्नान्धकारो विलयं प्रयाति। शम्भो समालोक्य जटाकलापे शशाङ्कखण्डं निजपुष्करेण स्वभग्नदन्तं प्रविचिन्त्य मौग्ध्यान्ता कर्ष्टु काम श्रियमातनोतु। विघ्नार्गलानां विनिपातनार्थं यं नारिकेलै कदलीफलाद्यै प्रभावयन्तो मदवारणास्यं प्रभुं सदाभीष्टमहं भजेतम्। यज्ञैरनेकैर्बहुभिस्तपोभिराराध्यमाद्यं गजराजवक्त्रं स्तुत्यानयायै विधिना स्तुवन्ति ते सर्वलक्ष्मी निधयो भवन्ति। इति श्रीगणेशस्तोत्रं सम्पूर्णम्।